ओम श्री गुरुभ्यो नमः। हरि ओम। नेत्राज्ञः केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविंदाय नमः, कृष्णाय नमः, मत्स्याय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रच्छन्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, दोक्षिताय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। तिष्ठन्नो मधुसाचः ये देवं बालकाः ये ते श्यामवेदेनां ब्रह्मकर्मकमारभे एतों भोः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मा भोज्योतिरसमृतं ब्रह्मभूर्भुवस्सुरं श्रीभगवताग्नेया भगवत्प्रीत्यर्थं सर्वे शोभने द्वितीयमुहूर्ते श्रीमहाविष्णुराज्ञेया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमनन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे हरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिक चान्द्रमानश्री शुभकृत्नाम संवत्सरे शुभपक्षे शुभऋतौ शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं विशेषनिर्दिष्टायां अस्यां शुभऋतौ यजमानस्य गोत्रस्य नन्दस्य गोत्रं చెప్పండి हरितस्य गोत्रस्य कामेश्वरनन्दस्य सुब्बलक्ष्मीनन्दस्य रघुरामनन्दस्य सहकुटुम्बानाम् अक्षतलगोत्रस्य भानुशङ्करनायकनन्दस्य अनितानायकनन्दस्य विवाहदिने पोषमदेवतानुग्रहग्रहस्य अक्षतलगोत्रस्य श्यामकुमारनन्दस्य जन्मदिनसमये पोषमदेवतानुग्रहग्रहस्य नावलगोत्रस्य सूर्यनारायणनन्दस्य उमामहेश्वरनन्दस्य विवाहदिने पोषमदेवतानुग्रहग्रहस्य शिवगोत्रस्य नवीनानन्दस्य जन्मदिनसमये पोषमदेवतानुग्रहग्रहस्य कौण्डिन्यगोत्रस्य कनकराजनन्दस्य सीतानन्दस्य विवाहदिने पोषमदेवतानुग्रहग्रहस्य वार्धवरस्य श्राव्यानन्दस्य जन्मदिनसमये पोषमदेवतानुग्रहग्रहस्य मधुरपालगोत्रस्य अयोकानन्दस्य जन्मदिनसमये पोषमदेवतानुग्रहग्रहस्य मार्कण्डेयगोत्रस्य वाणीश्रीनन्दस्य जन्मदिनसमये पोषमदेवतानुग्रहग्रहस्य काप्रवेणगोत्रस्य मुरलीनन्दस्य जन्मदिनसमये पोषमदेवतानुग्रहग्रहस्य विजयमहर्षिगोत्रस्य ईश्वरनन्दस्य सुजातानन्दस्य विवाहदिने पोषमदेवतानुग्रहग्रहस्य तलाटिगोत्रस्य शेखरनन्दस्य ललितानन्दस्य विवाहदिने पोषमदेवतानुग्रहग्रहस्य चण्डीशगोत्रस्य राकेशनन्दस्य जन्मदिनसमये पोषमदेवतानुग्रहग्रहस्य श्रीभगवताग्नेया भगवत्प्रीत्यर्थं दासन्यान्त्री देवी पोषमदेवता पूजाञ्जलिर्षि ओं ध्यानं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणमस्ते श्रीमाते नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नसिंहासनार्थदानमर्पयामि पादयोः वाद्यं समर्पयामि हस्तयोः समर्पयामि यज्ञोपवेदं मर्मं पवित्रं प्रजापतेर्य सहजं वस्तात् आयुष्मगुर्यं प्रतिमञ्च शुभ्रं यज्ञोपवेदं वामस्त्रिधः यज्ञोपवेतार्थम् अक्षतान् समर्पयामि। श्रीमाते नमः। अलङ्करणार्थं पुष्पं समर्पयामि। यज्ञमहर्षिगोत्रस्य विनोदनन्दस्य अनितानन्दस्य सहकुटुम्बानां उपनयनगोत्रस्य राजेन्द्रनन्दस्य अच्युतानन्दस्य मिहिरनन्दस्य ओंकारनन्दस्य सहकुटुम्बानां कश्यपगोत्रस्य मुकेश चैतन्यनन्दस्य सोनीनन्दस्य विकासनन्दस्य अभिषेकनन्दस्य सहकुटुम्बानां दामोदरगोत्रस्य वेङ्कटरमणनन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां अभुवनस्य गोत्रस्य वंशीनन्दस्य हेमजनस्य सहकुटुम्बानां उपनयनगोत्रस्य अशोक यादवनन्दस्य रूपालीनन्दस्य कौशिक यादवनन्दस्य सूरज यादवनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजनन्दस्य सीतानन्दस्य ऋत्विकनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य पारिजातनन्दस्य वेङ्कटेशनन्दस्य मञ्जुलानन्दस्य लक्ष्मीप्रसन्ननन्दस्य सहकुटुम्बानां चन्देश्वरगोत्रस्य अशोकनन्दस्य वेङ्कटलक्ष्मीनन्दस्य वरुणनन्दस्य देहानन्दस्य यादवनां सहकुटुम्बानां पैडिपालगोत्रस्य महेश्वर रघुनन्दस्य लक्ष्मी रत्नानन्दस्य चरणतेजनन्दस्य ज्ञानदीपनन्दस्य सहकुटुम्बानां रेड्डगोत्रस्य नवीन रेड्डनन्दस्य स्वप्नरेड्डनन्दस्य धन्यरेड्डनन्दस्य जयश्रीधरेड्डनन्दस्य सहकुटुम्बानां आनन्दऋषिगोत्रस्य रतनकुमारनन्दस्य राजेश्वरीनन्दस्य सहकुटुम्बानां पाण्डुरशिगोत्रस्य श्रीकान्तनन्दस्य नन्दितानन्दस्य रियांशनन्दस्य सहकुटुम्बानां कन्नडशिगोत्रस्य फणीन्द्रनन्दस्य
सारिकानंद तन्मयन सौर्यन तदगुणन अमरेश्वरस्य श्रवणकुमारानंद निखिलानंद एवंशीलन ध्यानानंद सदगुणन सांख्यानंद गोत्रस्य श्रीचरणनंदस्य विजयलक्ष्मीनंदस्य श्रीकांतनंदस्य अनुषानंदस्य वर्णिकानंदस्य संगातनं वेंकटश्रवंतिनं आहर्षं सात्विकं सदगुणन लोहितस्य गोत्रस्य कुमारभरतनंदस्य सरितानंदस्य नागसाई अभिचित्रानंद सदगुणन गोत्रस्य रवींद्रनाथ रेड्डीनंदस्य सुभाषिनंदस्य निहारिका रेड्डीनंदस्य कार्तिक रेड्डीनंदस्य सदगुणन कश्यपगोत्रस्य काव्यानंदस्य सदगुणन अर्जुनगोत्रस्य श्रवणीनंदस्य सदगुणन भगवताग्नेय भगवद्वेदंदासंज्ञान्द्रे देवी पदंदवता पूजनदेवस्यं श्रीमात्रे नमः नानाविध परिमलपत्र पुष्पपूजां करिष्ये ओम प्रकृते नमः विकृते नमः विद्याय नमः श्रद्धाय नमः विभूत्ये नमः शरभ्ये नमः परमात्मिकाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः शुचये नमः स्वाहाय नमः सुधाय नमः सुधाय नमः धन्याय नमः हिरण्मयाय नमः लक्ष्मी नमः नित्यपुष्टाय योगावत्ये नमः आदित्य नमः दित्य नमः दित्याय नमः वसुधाय नमः वसुधाय कमलाय नमः कांताय नमः कामाक्षय नमः क्रोधसंभवाय नमः नंदवराय नमः बुधये नमः नगाय नमः शोकाय नमः हरिवल्लभाय नमः मुक्ताय नमः नित्याय नमः लोकशोकविनाशाय नमः धनंजय नमः कमलाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्महस्ताय नमः पद्माक्षय नमः पद्मसुंदर्ये नमः पद्मोद्भवाय नमः पद्मनाभप्रियाय नमः रमाय नमः पद्मनाभाय नमः जय नमः पद्मिन्ये नमः पद्मनंदिन्ये नमः श्रीमन्ताय नमः सत्यसन्नाय नमः सदाशिवे नमः प्रभाय नमः चंद्रवदनाय नमः चंद्राय नमः चंद्र सहोदर्ये नमः चतुर्भुजाय नमः इंदिराय नमः इंद्रतीताय नमः आह्लादचरण्ये नमः पुरुषाय नमः शिवाय नमः शिवगत्ये नमः सत्ये नमः गणाय नमः विष्णुये नमः दारिद्र्यनाशिन्ये नमः गिरिपुष्करण्ये नमः शान्ताय नमः शुक्लमाल्याम्बराय नमः श्रिये नमः भास्कर्ये नमः बिल्वङ्गाय नमः वरारोहाय नमः ऐश्वर्ये नमः वसुन्धराय नमः वराङ्गाय नमः हरण्ये नमः हेममालिन्ये नमः दलदान्यरक्ते नमः हृदये नमः श्रेणसौम्याय नमः ध्रुववेकनदानन्दाय नमः वरलक्ष्म्यै नमः वसुप्रदाय नमः हिरण्यप्राकाराय नमः समुद्रतुल्याय नमः धियाय नमः मङ्गलादेव्यै नमः विष्णुभक्त्यस्थलस्थिताय नमः नारायणसभासुताय नमः दारिद्र्यसंजन्ये नमः सर्ववत्रवारिणे नमः नवदुर्गाय नमः महाकाल्यै नमः ब्रह्मविष्णुवासिन्यै नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्यै नमः श्रीमात्रे नमः ओम जातवेदस्य नमः सोमवाराति यतो नदहाति वेदः सानास्पर्श दुर्गा निष्पान आवेकसंयन्द्रिताग्निः तामग्निवर्णान् तपसाज्वलन्तीं भैरवसहिङ्गमभयज्युष्टां दुर्गां देवीं शरणमहं प्रपद्ये सतरसितरसे नमः अग्ने त्वं वारयानुव्यो अस्मान् स्वस्य दुर्गाय विश्वा आपोसवृल्लि बाहुराण उर्विवा दोकाय तनयाय दुर्यो विश्वानिनो दुर्गः जातवेदस्मिन्मन्मनावा दुर्गादिवर्षे अग्ने अत्रिवन्मनसा गुणान् अस्माकं भूतविद नमो नमः दुर्गादिदविन्दः मनमन्त्रमग्निबुद्धिर्यो परमहंसस्य धनः दुर्गानदिस्पाक्षामद्देवो अदितिर्दात्यग्निः प्रत्नाश्रमेभ्यो स्वरेन्द्रनाथ भूतामभ्यसुद्धिः पञ्च अज्ञातमं विद्यस्व सम्बिन्दतो भगवान् विश्वा गोपविष्णुमे योगः कुन्दमे विष्णु रणसञ्जर्यमनागसपुष्टमहितं वदामः वैष्णवीं लोक ह्यमाद्यन्तां जात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ शान्तिः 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 ओम हिरण्यवर्णां हरिणीं सुवर्णदस्युतां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां महावः जातवेदो लक्ष्मीमवगानयं यस्यां हिरण्यं चिन्तयङ्गामः सम्भृशानम् अश्वपूर्वान्नधमद्याम् अस्मिनादप्रबोधिनीं श्रियं देवी उपह्वये श्रीरमादेवी शरत्संसोऽस्मितां हिरण्यप्राकारामाद्रां ददन्ति तत्रान्तर्पयन्ति पद्मेशितां पद्मवर्णान्तां हिमवह्वये श्रियं चन्द्राम्बरभासामितसागरन्तेन्द्रियं लोके देवविष्णां दारान्तां पद्मिनीं तन्महं प्रपद्ये लक्ष्मीरमेणस्य दाञ्चन्द्रनेनादित्यवर्णेन च वसोति जातो वनस्पतिस्थो वृक्षोरविर्वा तस्य फलानि तवदानन्तु मायान्तरायाश्च बाह्या अलक्ष्मीर्वैतुमान् देवदेवः कीर्तिः समनासः प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तनदृष्टिवासामरान् ज्येष्ठामलक्ष्मीः स्मर्दयाम्यम् अभूतमहवृद्धिं च सर्वाणि कृतनेत्रकालिबन्धप्राणादिराजनित्योष्टा हरिसनिमेतरिगन्धर्वभूतानन्तामिहवह्वयेस्य श्रीर्मे भजतु अलक्ष्मीर्मे असतु मनसर्कामहाभोजं वाजस्सत्यमतीमहि अस्मिनागं योगमन्नस्यामि श्रीयदामिता अतमेन प्रजाभूतमेषमवकर्तमां प्रियं वाचयमेतले मातरं पद्ममालिनि आकस्रेन्द्रनिदानदिक्लीडवसमेन्द्रे देवीं मातरं प्रियं वाचयमेतले आद्रां दुष्करीं पुष्टिस्वर्णान्
हिरण्मयीं लक्ष्मीं जातवेदमहावः आद्रां यत्कर्णीं लक्ष्मीं मङ्गलावतवाणीं तत्रां हिरण्मयीं लक्ष्मीं जातवेदमहावः तां महावः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रबोधन्ताभूतास्यस्वान् विन्दे जन्पुरुषाणां यशते प्रयातोस्वादुजाताचरन्मां श्रियः आनन्दकर्मस्यैवादिप्रेरितः वयं देवी देवता पद्मान्ये पद्मो पद्माक्षी पद्मसंवे पद्माक्षी सत्युं नमाम्यहम् अस्मदायक्षगोदायितनदाय महादनेतनम्यजरां देवी सर्वकामार्थसिद्धये अनन्दाय नमः राजाद्वर्गन्धदानां भोसिमाता ईश्वरमङ्गलवतुमम् इन्द्रावां लक्ष्मी मीशानां सूर्यावां श्रियमेश्वरीं चंद्र सूर्याग्नि सर्वावां श्री महालक्ष्मी वास्महे दामंधनं सूर्यो धनं वसुः धनं इन्द्रो बृहस्पतिर्वर्णं धनमस्ते वैनते यशोमं वसमं रुद्रः स्वमन्दनस्य स्वामिनो मह्यन्ददातु स्वामिनी नक्रोदो न समात्सर्यं नरोगो न सुकामति भवन्तीर्थपुण्यानां भक्तानां श्रीसुरोत्तं जपैतदा हरिशन्तु देवी बावर दिवोऽग्रस्य विद्युतः रोहन्ति बुधे सर्ववीर्याण्यवग्रं हद्विशोदहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलाय दक्षि विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मे सन्निधत्तां यातां पद्माधनस्ता विप्लकटितटी पद्मभद्रा यदाक्षी गम्भीरावर्तना विस्तां हर्णमिता शुभ्रवस्त्रधरीयं लक्ष्मीर्दिव्ये गजेन्द्रैः मणिगणगजितैः स्नापिता हेमकुम्भैः नित्यं च पद्महस्ता नमोऽस्तु गृहे यजमानस्य गृहे सर्वमाङ्गल्ययुक्तं लक्ष्मीं क्षीरसमुद्रराजतनीयां श्रीरङ्गदामेश्वरीं दासीभूतमस्योनितां तुलसीकदीपाङ्गुरां श्रीमन्मन्दकटाक्षलक्षदुवब्रह्मेन्द्रं द्वादरां आं त्रैलोक्यकुटुम्बिनीं तरसिजां वन्दे मुकुन्दप्रियां चित्तलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्नां सर्वदा प्रान्तसौभाग्यविदुमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां नेत्रां वदेहम् अम्बाञ्जगदीश्वरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमस्ते श्रीनाथ्ये नमः नानाविधपरिमलपत्रपुष्पपूजां समर्पयामि धूपम् धूपमागामयं साक्षात् दीपन्दस्य नैवेद्यम् ॐ भूर्भुवस्सुवः ओम मंत्रपुष्पं गणपतिराजाय साहिनीति नमो वयं वै श्रवणाय ब्रह्मे सनङ्गामाङ्कामगामाय मश्यङ्गामेश्वरो वै श्रवणदधुर्वेलाय श्रवणाय महाराजाय नमः ओं तद्ब्रह्म ओं तद्वायुः ओं तदात्मा ओं तत्सत्यं ओं तत्सर्वं ओं तत्प्रणवन्तः भूतेषु विष्णुमतिशत्वं यज्ञास्वं षट्कारस्वं इन्द्रस्वं रुद्रस्वं विष्णुत्वं ब्रह्मास्वं तद्जापति हेमन्ताप आभूष्य चिरसमृद्धं ब्रह्मभूर्वस्वरं ईशानसर्वविद्यानाम् ईश्वरसर्वभूतानां ब्रह्माधिपति ब्रह्मादिति ब्रह्मा शिवमे असुसदा शिवं देवोति सुवर्णदिव्य मन्त्रपतिपति विलक्षणं ज्ञानिकान्तिपापनि ब्रह्माण्डवदानिदानदानवेक्षति विलक्षणं मदे मदे पापो भगवन्महं भवान् भवद्भवत्रायणं या देवा शरणाग्रवतला अन्नदानन्नास्ति तमेव शरणं मम तस्मात् कारुण्यभावेन दक्षिणकृति अवैद्योत प्रदक्षिणनमस्कार शास्त्राङ्ग नमस्कार अपराध नमस्कार पूजां समर्पयामि